संसारदावा नलविदलोका त्रनायकारुण्यगणागणत्वं प्रप्तस्य कल्याण गुणार्णवस्य वन्दे गुरो श्रीचरणरविन्दं महाप्रभु कीर्तननृत्यगीता वादित्रवाद्यान्मनसुरसेना रोमाञ्चकं श्रुतारङ्गवाजो वन्दे गुरो श्रीचरणारविन्दम् श्रीविग्रहाराधनहृदयनाना शृङ्गारतन्मन्दिरमार्जनादौ उक्तस्य भक्तांश्च नियुञ्जतोऽपि वन्दे गुरो श्रीचरणरविन्दं चतुर्विधा श्रीभगवत्प्रसादो स्वादन्नतृप्तान् हरिभक्तसङ्गं कृत्वैव तृप्तिं भजत सदैव वन्दे गुरो श्रीचरणरविन्दं श्रीराधिका माधवयोरपार माधुर्यलीला गुणरूपनं प्रतिक्षणस्वादनलोलुपस्य वन्दे गुरो श्रीचरणरविन्दं निकुञ्जयुनो प्रतिकेलिसिद्धये यायालिभेदुक्तिरपेक्षणीया तत्रापि दक्षरतिवल्लभस्य वन्दे गुरो श्रीचरणरविन्दम् साक्षात् हरित्वेन समस्तशास्त्रे उक्तस्तथा भाव्यत एव सति किन्तु प्रबोध्य प्रिय एव तस्य वन्दे गुरो श्रीचरणरविन्दं यस्य प्रसादात् भगवत्प्रसादो यस्य प्रसादात् गति कुतोऽपि ध्यायन्तु तस्य यशस्ति सन्ध्यं वन्दे गुरो श्रीचरणरविन्दम् नमः ॐ विष्णुपदाय कृष्णप्रेष्ठाय